श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसाधनम्। प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती। धीनामभित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते पदिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म दत्तं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्यहं कविगं समुद्रेन्तं विश्वशम्भुवं पद्मघोषप्रतीघासकं हृदयं चाप्यधामकम् अधोनिश्चापदस्त्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भत्याघोषसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महालग्निर्विश्वार्चिर्विश्वतोमुखः सोऽगर्भग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्तुमधश्याहीरश्मयस्तस्य सन्तता सन्तापयतु स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः देवारशूकवत्तन्वे भेदाभास्वच्चणोपमा तस्य आशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिः सेन्द्र सोऽक्षर परमश्वराढ पृथगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यश्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावाणस्य महिमा अधोऽध्यायागश्च पौरुषः आदोऽस्य विश्वभूतानि त्रिपादस्यामृतं धिपे त्रिपादोऽर्थोदयेत्पुरुषः आदोऽस्य हेहात्मवात्मनः ततो विश्वं विक्रामद आसनानशनेऽभि तस्माद्भिराडजायत विराजो अधिपूरुषः तदाधो अत्यरिष्टथ पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वतः वसन्तो अस्यासीधाध्यम् गिरेष्मयित्मत्सरद्भविः सप्तास्यासन् परितयः त्रिसप्तक्समिदकृताः देवायत्यघ्यन्तन्वानाः अभद्नन् पुरुषं वशं तैयज्ञं परिहिषे प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्ता आध्यार्षयश्च ये तस्मादज्ञात् सर्वौतः सम्प्रतं बृहदाध्यम् अशोकस्ताकुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादज्ञात् सर्वहुतः ऋतस्सामाणि सग्धिरे छन्दागुंसि सग्धिरे तस्माद् यथस्तस्मान् जायत
तस्मादश्वाजायन्थ एकेशो भयादतः गावो हदग्जुरे तस्माज्जाता अजावयः यत्पुरुषं व्यततुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु काभूरुपादा उच्छयद ब्राह्मणोः मुखमासीत् बाहुराजन्यकृतः ऊरुतस्य यत्वैश्च पभ्यागुं शूद्रो अजायत चन्द्रमामनसो जातः चक्षुः सूर्यो अजायत राजेन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षम् शेष्णोद्यो समवर्तत अभ्यां भूमिर्दशस्तोत्राद् तथा लोकागम् अकल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विपथनि यदास्ते दादा पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशस्ततस्रजः तमेवं विद्वान्नमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्य चन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्बोध पृथिव्यैरस आक्ष विश्वकर्मणः समवर्तसादि तस्य त्वष्टा वितद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृत इह भवति नान्यः पन्था विद्यते हनाय प्रजापतिः शर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरेर्चेनां पदमिच्छन्ति भेदसः यो देवेभ्यः दवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे रेश्च ते लक्ष्मेश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याख्यम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्छय्योरावृणीमहे गातुं यज्ञपदये दैवीर्स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु बेढदं तन्नो अस्तु द्विपदे तञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् गणनायकं गणेश्वरं गणनायकं गणेश्वरं गणनायकं गणेश्वरं गणनायकं गणेश्वरं गौरीतनयं गजाननं गौरीतनयं
Hare Krishna,
Govinda
राधे राधे गोविंद राधे कृष्णा राधे कृष्ण राधे कृष्ण राधे कृष्णा राधे कृष्णा राधे कृष्ण राधे कृष्ण राधे कृष्णा राधे कृष्णा राधे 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 कृष्ण राधे कृष्ण राधे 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 कृष्णा राधे कृष्णा राधे कृष्ण राधे कृष्ण भांग पहलिया राधाई भांग पवनिया राधाई नाचे संग संग कृष्ण कन्हाई राधे संग संग कृष्ण कन्हाई गोपी रास रसाई गोपी रास रसाई गोपी रास रसाई गोपी रास रसाई राधे कृष्णा राधे कृष्णा राधे कृष्ण राधे कृष्ण राधे कृष्णा राधे कृष्णा राधे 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 कृष्ण राधे कृष्ण राधे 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 कृष्णा राधे कृष्णा राधे कृष्ण राधे कृष्ण भांग पहलिया राधाई राधे पवनिया राधाई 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 भांग पहलिया राधाई राधे पवनिया राधाई नाचे संग संग कृष्ण कन्हाई नाचे संग संग कृष्ण कन्हाई गोपी रास रसाई गोपी रास रसाई गोपी रास रसाई गोपी रास रसाई राधे कृष्णा राधे कृष्णा शांति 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 समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु ॐ शान्ति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की